सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्। श्री गुरुभ्यो नमः। हरिः ओम्। हरि ओम् नमः सर्वेभ्यः पुनरेकवारम् अस्माकं संस्कृतकक्षायां भाषाविषयस्य मम स्क्रीन् अपि शेर् करोमि अत्र एकनिमिषम्। दृश्यते वा स्क्रीन्? अस्तु तर्हि अत्र गतकक्षायां यत् पठितम् अस्माभिः कर्मणि प्रयोगस्य विषये च भावे प्रयोगस्य परिचयः जातः लट् लकार विषये प्राधान्यतया। तत्रत्य ये अभ्यासाः आसन् तान् गृहपाठरूपेण कुर्मः इति अस्माकं निर्धारितम् आसीत्। सर्वैः कृतम् इति मन्ये। प्रश्नाः सन्ति चेत् चर्चयिष्यामः। प्रश्नः अस्तु वदतु। पेज् 144 फर्स्ट क्वेश्चन। एकः भिक्षुकः अस्ति। तो अस्ति will be converted to what? एकः भिक्षुकः अस्ति 144 इति उक्तवती खलु? So I put ekena bhikshakena and then asti. I wasn't sure what. अस्ति इत्यस्य किं भवितुमर्हति? अस् धातोः As कर्मणि प्रयोगे भावे प्रयोग नास्ति? भावे प्रयोगे आमां भावे प्रयोगे आम्। Is it bhuyate? That's bhavati, na? न अस् धातोः भूधातोः तत्र सामान्यप्रयोगः भवति। भवत्याः किं चिन्तनमस्ति? एकेन भिक्षुकेन किम्? Is it vidyate? विद्यते समानार्थकः अस्ति इति तु सत्यं, किन्तु साक्षात् यदि वदामः चेत् भूयते इत्येव। Bhuyate, okay. So what is the difference between us and bhu dhatu? It seems to be the same. ट्रू। भेदः तु अस्ति। यथा वर्तते, अस्ति, भवति, विद्यते। यदि लट् लकारस्य एव रूपाणि चिन्तयामः तर्हि अस्ति, भवति, वर्तते इति बहवः धातवः सन्ति, समानार्थकाः एव खलु। तर्हि तेषां सूक्ष्मभेदः तु अस्ति एव। कुत्र कस्य धातोः प्रयोगः इति अर्थानुभेदेन वक्तुः विवक्षानुगुणमपि भवितुम् अर्हति। सर्वेषां भाषायाम् एतादृशी एव स्थितिः खलु। समानार्थकः बहवः वर्ब्स् वक्तुं शक्नुमः। तर्हि सूक्ष्मभेदः अस्ति। कुत्रचित् किं भवति इत्युक्ते कस्मिंश्चित् प्रयोगे प्रत्येकस्य धातोः रूपाणि न सन्ति। यथा भावे प्रयोगे अस् धातोः यदि सामान्यतया प्रयोगः न दृश्यते तर्हि समीपवर्ती यः धातुः तस्य रूपाणि तत्र अङ्गीक्रियन्ते। मीनिंग whatever is adjacent dhatu, if there is no form in a certain form that is prevalent and the closest whatever is used, that is codified as the right form. Because again, grammar came later, right? So because of that, you will see the such cases. Like if we look at as dhatuhu, like us and bhu, the lit lakar, lut lakar is all follows bhu for us also. Correct. As dhatu द्वितीयगणस्य तत्र अस् धातोः लट् लकार सत्यं, लुट् लकार भविष्यत्कालस्य किं भवति? भविष्यति। यद्यपि वर्तमानकाले अस्ति किन्तु भविष्यत्काले किम् अस्ति? अशिष्यति। एतादृशं किमपि नास्ति, भविष्यति एव। उत्तमम् उदाहरणम्।
तथैव अन्येषु लकारेषु अपि, किन्तु लट् लकारस्य अस्माकं परिचयः जातः, तर्हि तत् उदाहरणं दृष्ट्वा अस्माकं यत् चिन्तनमस्ति तस्य विषये अत्र पुष्टिः भवति। स्पष्टं वा गोकुल महोदय? तर्हि कर्मणि प्रयोगे अस् धातोः किं भूयते। अत्र साक्षात् दत्तं वा न वा इति अहं पश्यन् अस्मि। अष्टाध्यायी मध्ये तत्र कर्मणि भावे प्रयोगस्य विषये किमपि नास्ति, क्षम्यतां, भावे प्रयोगस्य विषये अपि अस्तु। उत्तमः प्रश्नः। एतादृशः प्रयोगः भवितुम् अर्हति। कस्यचित् धातोः सर्वेषु लकारेषु, प्रत्येकस्य धातोः सर्वेषु लकारेषु सर्वाणि रूपाणि भवन्ति एव इति नास्ति। स्पष्टं वा अर्थः? प्रत्येकस्य धातोः सर्वेषु लकारेषु सर्वाणि रूपाणि भवन्ति एव इति नियमः नास्ति। कुत्रचित् यदि रूपाणि न सन्ति, अन्यस्य कस्यापि समानार्थकधातोः रूपाणि यदि लौकिके प्रयुज्यन्ते तर्हि तदपि समीचीनम् इति फलितार्थः। कन्क्लूजन्। अस्तु, अन्यः प्रश्नः? The seventh sentence, I had a question regarding tasmin dine sangruhitani kagadaani pruthak karoti iti the bhave prayoge, right? अस्य भावे प्रयोगे परिवर्तनं कर्तव्यम् अस्माभिः। So is that saha would be like there because it is a pruthak karoti is a kriya pada. सः इत्युक्ते अत्र कुत्र? So I put it down the answer like this: tasmin dine tena sangruhitani kagadaani pruthak kriyate. पृथक् क्रियते वा क्रियन्ते? क्रियन्ते। So then it is कर्मणि प्रयोग। तर्हि अत्र कर्मणि अपि भवितुमर्हति खलु। अत्र केवलं भावे इति नास्ति। उपरितन अस्य अभ्यासस्य इन्स्ट्रक्षन् यत् किमस्ति तत् पठतु एकवारम्। उपरितनान् अंशान् गोकुल महोदय पठतु। उपरितनान् अंशान् मनसि निधाय अधः लिखितायाः कथायाः कर्मणि भावे वा प्रयोग परिवर्तनं कुरुत। मिक्स्ड एक्सरसाइज। यत्र भावे भवति भावे एव कुर्वन्तु, यत्र कर्मणि भवति तत्र कर्मणि परिवर्तनं कुर्वन्तु। तर्हि अत्र अस्माभिः अवधेयं यत्र करोति कृधातुः सकर्मकधातुः खलु। तर्हि तस्य कर्मणि प्रयोगपरिवर्तनं भवितुम् अर्हति। तर्हि अत्र कागदानि इति बहुवचनान्तपदं नपुंसकलिङ्गं, तस्य प्रथमा द्वितीया विभक्तौ रूपाणि समानानि। तर्हि कर्मणि प्रयोगः भवितुमर्हति। भवत्याः यत् उक्तं तत् समीचीनमेव, केवलं तस्मिन् दिने सङ्गृहीतानि कागदानि पृथक् क्रियन्ते इति कर्मणि प्रयोगः। साक्षात् वाक्ये कर्तृपदं नास्ति मूलवाक्ये, तर्हि तत्र सः अथवा अन्यत् किमपि अस्माभिः तस्य आवश्यकता अपि नास्ति। तेन इति वक्तव्यम् इति नास्ति खलु। केवलं कागदानि पृथक् क्रियन्ते इति उक्तं चेदपि समीचीनम्। सः अथवा तेन इति स्थापनम् आवश्यकं नास्ति। स्पष्टं वा गिरा महोदय? So I put it as kuryante. There is no word as kuryante, right? नास्ति। Kriyante. क्रियन्ते, क्रियते, क्रियन्ते। But that is karmani prayogi, right? So in the what you are saying, it's
कर्मणि इति then we have to make it Correct. भावे प्रयोगे. न न न So कर्मणि भवितुमर्हति चेत् कर्मणि एव खलु. यदा कर्मणि प्रयोगः भवितुम् अर्हति चेत् कर्मणि एव कर्तव्यम्. so the sentence is कर्तरि प्रयोग, right? यत् दत्तमस्ति तत् कर्तरि प्रयोगे, किन्तु तस्य परिवर्तनं क्रियापदम् अनुसृत्य यदि कर्मणि परिवर्तनं भवितुम् अर्हति चेत् अस्माभिः कर्मणि प्रयोगे परिवर्तनं कर्तव्यम्. यदि क्रियापदम् अकर्मकधातुः क्रियापदे भावे प्रयोग एव भवितुम् अर्हति तर्हि तत्र भावे प्रयोगे तु बहुवचनान्तं पदं रूपं नास्ति इति मत्वा तादृशमेव कर्तव्यम्. किन्तु कृ धातोः कर्मणि प्रयोगे परिवर्तनं भवितुम् अर्हति. अस्माभिः दृष्टं पूर्वमपि. यथा पेज् 130 मध्ये प्रथमे वाक्ये एव कार्यक्रमाः क्रियन्ते खलु इति. पेज् 130 सर्वे पश्यन्तु एकवारम्. अस्ति वा सर्वेषां हस्ते पुस्तकं? पेज् 130 ते प्रधानाचार्य किं वदति? गिरामहोदय पठतु एकवारम्. प्रधानाचार्य संस्कृतसप्ताहस्य आचरणसन्दर्भे अस्माभिः प्रतिवर्षं बहवः कार्यक्रमाः क्रियन्ते. तर्हि क्रियन्ते इति भवति. कार्यक्रमाः इति बहुवचनपदं बहुवचनान्तरूपं. तर्हि क्रियन्ते इति भवितुम् अर्हति. कृ धातुः सकर्मकधातुः. उत्तमः प्रश्नः. सर्वत्र भावे प्रयोगे एव परिवर्तनं कुर्वन्तु इति नास्ति अस्मिन् अभ्यासे. यथा गोकुलमहोदयेन पठितम् इदानीमेव कर्मणि भावे वा प्रयोगपरिवर्तनं कुरुत. अन्यः प्रश्नः? उत्तमं. सर्वैः गृहपाठं कृतम् इति दृष्ट्वा महान् सन्तोषः जातः. तर्हि यैः न कृतं तेषां कृते इति नज् इति चिन्तयन्तु. अस्तु. अन्ये प्रश्नाः न सन्ति चेत् अग्रे सरेम. अस्माकं सः एव विषयः कर्मणि भावे प्रयोगः सः एव विषयः अग्रे सरति. एतावत्पर्यन्तम् अस्माभिः किं किं दृष्टं? कर्मणि प्रयोगः, भावे प्रयोगः, लट् लकारे वर्तमानकालस्य विषये एव अस्माकं चिन्तनं जातम्. अस्माकं चिन्तयन्तु कर्मणि प्रयोगस्य अन्येषु लकारेषु अपि रूपं भवितुम् अर्हति खलु. यथा अस्माकं मुख्य उदाहरणं किमस्ति? बालकः ग्रन्थं पठति खलु. तस्य कर्मणि प्रयोगे किं भवति? बालकेन ग्रन्थः पठ्यते. उत्तमं. कदा पठ्यते? इदानीं वा अद्य वा श्वः वा ह्यः? इदानीं वर्तमानकाले खलु. किन्तु बालकेन ग्रन्थः यदि ह्यः पठितः, ह्यः इत्युक्ते तर्हि तत्रापि कर्मणि प्रयोगे भवितुमर्हति. स्पष्टं? तर्हि कथं वदामः इति प्रश्नः उदेति. तथैव बालकः ग्रन्थं प्रायः श्वः पठिष्यति. तत्रापि कर्तरि प्रयोगस्य स्थाने यदि कर्मणि प्रयोगं चित्वा वयं वदामः तर्हि कथं वदिष्यामः इति प्रश्नः उदेति. तथैव अन्येषु लकारेषु अपि लोट् लकारस्य किं, लङ् लकारस्य किं, लोट् लकारस्य किं, सर्वेषु लकारेषु कर्मणि प्रयोगः अपि भवितुम् अर्हति. So in lot lakar, how do you talk about past? लोट् लकार कालवाचकः नास्ति. लोट् लकार विधिसम्भावनार्थम् अस्ति खलु. तर्हि प्रायः तस्य उपयोगं वर्तमानकालस्य विषये भविष्यत्कालस्य विषये एव भवति. सत्यं प्रायः. किन्तु साक्षात् लोट् लकारः कालस्य विषये नास्ति, कालवाचकः नास्ति. So if I say Bhavan
tatra gacchatu. Hmm. So it's a request or an order, right? Satyam. But how do I translate to yesterday? तथा प्रयोगं भवितुं नार्हति इति भवतः आशयः अस्ति। यत्र कुत्रापि आज्ञा भवति, आज्ञा तु वर्तमानकालस्य विषये नो चेत् भविष्यत्कालस्य विषये एव भवति खलु। भूतकालस्य विषये आज्ञार्थरूपं कथं वा वयं प्रयोक्तुं शक्नुमः इति उत्तमः प्रश्नः। प्रायः तथा नास्ति, किन्तु कालस्य विषये नास्ति इति एव अस्माकं चिन्तनम्। आज्ञा विधिः विषये लोट्लकारस्य प्रयोगः इत्येव आशयः। कस्मिन् काले तस्य प्रयोगः भवति इति अन्यः विषयः। भवतः प्रश्नः समीचीनः एव। अस्तु, तर्हि एतत् स्पष्टं चेत् कर्मणि भावे प्रयोगाः लोट्लकारे कथं भवितुम् अर्हन्ति इति अस्माकम् अग्रिमः विषयः। तस्य विषये एव अग्रिमः अध्यायः। मया अत्र स्क्रीन् अपि शेर् कृतमस्ति, सर्वैः दृश्यते वा? तर्हि शिरीष महोदय एव पठतु। जन्तुशाला वीक्ष्यताम्। एतत् सम्भाषणम् उच्चैः पठत। माता विवेक उत्थीयतां, शीघ्रम् उत्थीयतां, षड्वादनं सञ्जातम्। विवेकः: अद्य तु रविवासरः। माता: सत्यं, किन्तु अद्य सर्वैः जन्तुशाला गन्तव्या अस्ति। पित्रा अपि अस्माभिः सह आगम्यते। न स्मर्यते किम्? Should I read ahead? Yeah. Okay. विवेकः वदति: आम्, स्मृतम्। उमेश, प्रकाश, राधिके, उत्थीयताम्, सर्वैः उत्थीयताम्, स्नानादिकं शीघ्रं समाप्यताम्। अद्य वयं जन्तुशालां द्रष्टुं गच्छामः। पिता: शैलजे, भवत्या शीघ्रं पाकः निर्मीयताम्। आवश्यकं चेत् सर्वेषां साहाय्यं स्वीक्रियताम्। 9 वादने प्रस्थानं कुर्मः। तावता सर्वैः सज्जैः भूयताम्। किं भवति अग्रिमं वाक्यं? तत्र समापनीयं। सर्वे विवेकस्य परिवारः अग्रिमं वाक्यं पठित्वा सर्वे मिलित्वा जन्तुशालाम् आगच्छन्ति इति किं वदामः, नाटके किमस्ति? प्रथमः प्रसङ्गः। तर्हि किं भवति अत्र? जन्तुशाला इत्युक्ते किम्? ज़ू। आमाम्। अस्माकं वयं सर्वे जन्तवः। जन्तुविशेषाः प्रादेशिकभाषायां जन्तु इत्युक्ते germs, or sometimes they call it as insects. Bhavit Marathi bhasha, even the centipede, millipede, that category is also called as jantu. So pradeshik bhashayam praya artha भिन्नः भवितुम् अर्हति, किन्तु संस्कृतभाषायां जन्तु इत्युक्ते बीइंग, लिविंग बीइंग, जीवति। जन् धातुः एव रूपं जन्तु, जीवति सः यः। तर्हि वयं सर्वे जन्तवः, जन्तुविशेषाः वयं सर्वे। जन्तुशाला इत्युक्ते should we say jiyati iti jantu? Jiyati, is it correct? जायते Jayate is for born, right? Born. जीवति इत्यपि वक्तुं शक्नुमः। आमाम्। यः जीवति सः जन्तुः। अस्तु, प्रायः सामान्यतया लौकिकार्थं तथं वक्तुं शक्नुमः।
हा तर्हि अत्र किं किं भवति माता किं वदति विवेक उत्थीयताम् उत्थीयताम् शीघ्रम् उत्थीयताम् षड्वादनं सञ्जातम् उत्थीयताम् अस्य स्थाने प्रायः कस्य रूपस्य प्रयोगम् अस्माभिः दृष्टं पूर्वम् उत्तिष्ठतु उत्तिष्ठतु उत्तमं बहु उत्तमं विवेक उत्तिष्ठतु उत्तिष्ठतु इत्युक्ते wake up get up get up stand up there is no confusion there get up stand up move do things right उत्तिष्ठतु विवेक उत्तिष्ठतु लोट लकार कर्तरी प्रयोगः कः उत्तिष्ठतु विवेक त्वम् उत्तिष्ठतु भवान् उत्तिष्ठतु त्वम् उत्तिष्ठ इति भवति भवान् उत्तिष्ठतु इत्यर्थः प्रयोगः सः उत्तिष्ठतु अत्र किं भवति उत्थीयताम् इत्युक्ते आङ्ग्लभाषायां वदतु please get up कृपया उत्तिष्ठतु it is the same thing, right? प्लीज गेट अप इज व्हाट कृपया उत्तिष्ठतु गेट अप स्टिल उत्तिष्ठतु खलु प्रायः आङ्ग्लभाषायाम् एतादृशं रूपं साधारणतया नास्ति किन्तु प्रयत्नं करोतु So, Get going. so we should look at the Kriya Padam first, right? So it is ut. What is the dhatu? Ut. स्था धातु Stha. Okay. Who is the upasarga? Okay. स्था Stha. धातुः तिष्ठति इति भवति So stha dhatu is sakarma or akarma. Should we find out that or not necessary? पश्यन्तु किन्तु स्था धातु चिन्तयतु अपि खलु तिष्ठति सामान्यतया यदि उपसर्ग नास्ति चेत् किं भवति स्था धातुः तिष्ठति सः तिष्ठति So तिष्ठति इत्युक्ते किम् tishtati to sit. सिट् उत्तिष्ठति Get up. Get up. गेट् अप् उत् उपसर्गेण तिष्ठति स्था धातोः लट् लकाररूपम् उत्तिष्ठति तिष्ठति उत्तिष्ठति तर्हि तत्र का इस् अकर्मकः It is akarmaka. चिन्तयित्वा अपि वक्तुं शक्नुमः खलु ऊहां कर्तुं शक्नुमः सः तिष्ठति अत्र कर्म अस्ति वा नास्ति खलु नास्ति कर्ता किञ्चित् कार्यं करोति कर्ता किञ्चित् कार्यं करोति सः तिष्ठति आसन्दे तिष्ठति आसन्दः अधिकरणं सप्तम्यन्तम् अधिकरणं वक्तुं शक्नुमः आसन्दे किन्तु कर्मपदं तु नास्ति अकर्मक धातुः स्पष्टम् उत्तिष्ठतु लोट् लकाररूपं तिष्ठतु उत्तिष्ठतु स्पष्टं वा सर्वेषां कृते एतादृशम् तर्हि अत्र उत्थीयताम् इत्युक्ते किम् इत्युक्ते गेटिंग अप शुड हैपन So Getting this up is should a bhave prayog, right? This is bhave prayog. भावे प्रयोग it's about time to get up getting up should happen So it is not like telling him directly that you get up. Tvam utti is not that. well it depends how it is taken Okay. if it is getting up should happen otherwise ... Then Well, it says Viveka, right? So first Sambodhan Sambodhanam already is, happening. सम्बोधनं तु अस्ति एव किन्तु अत्र So प्रसङ्गानुगुणं तद् आज्ञा अस्ति वा विधिः अस्ति वा याचना अस्ति वा इति वक्तुं शक्नुमः कुत्रचित् प्रार्थना भवति लोट्लकारस्य उपयोगः सर्वत्र केवलम् आज्ञा इति नास्ति आमन्त्रणं निमन्त्रणं प्रार्थना विधि सम्भावना एते बहवः भावाः भवितुमर्हति लोट्लकारस्य तर्हि सर्वत्र आज्ञा इति नास्ति यदि अस्माकं गृहे कश्चन गुरुः आगच्छति इति चिन्तयतु तर्हि वयं किं वदामः कृपया मध्ये आगच्छन्तु बहुवचनान्तं प्रयोगं कुर्मः आदरार्थे आदरार्थम. तर्हि आगच्छन्तु इति आज्ञा अस्ति वा नास्ति Request. विधिः अस्ति वा नास्ति
आमन्त्रणमस्ति, निमन्त्रणम् आमन्त्रणं तत्रापि भेदः अस्ति। तर्हि अत्र उत्थीयतां मम आशयः किमस्ति इत्युक्ते प्रसङ्गानुगुणं लोट्लकारस्य भावः कः तत्र भेदः भवितुमर्हति। अत्र उत्थीयताम् इति माता वदति विवेकं, 6 वादनं सञ्जातम् इत्यपि वदति खलु। 6 वादनं सञ्जातम् इत्युक्ते 6 o'clock has happened. happened. 6 वादनं सञ्जातम्, it's 6 o'clock happened. शीघ्रम् उत्थीयताम्। स्पष्टम्? अर्थः स्पष्टं वा न वा? You have to understand the context mainly, then the usage will become clear. उत्थीयताम्। तर्हि स्था धातुः एव उत् उपसर्ग भावे प्रयोग लोटलकाररूपं। तत्र ति एव अस्ति, तत्र सन्धिं भूत्वा किञ्चित् बहु सन्धिकार्यं भवति। अत्र उत्थीयताम् इति रूपं भवति। अस्तु, तर्हि केवलं स्था धातोः यदि रूपाणि भवन्तः पश्यन्ति चेत् अत्र स्क्रीन् शेर् करोमि वा? And this is the same for ekvachan and bahuvachan, right? It's all the same. किमर्थं भावे भावे प्रयोगः इति। भावे प्रयोगः अस्ति स्म अत्र। आमां, भावे प्रयोगस्य विषये तु नास्ति एव अष्टाध्याय्याम्। अस्तु, तर्हि एतत् स्पष्टम्। उत्थीयताम् इति स्था धातुः उत् उपसर्गः भावे प्रयोगः। स्पष्टम्? विवेकः किं वदति? अद्य तु रविवासरः। तर्हि माता किं वदति? वयं जन्तुशाला इति गन्तव्या। जन्तुशाला गन्तव्या अस्ति। अत्र कीदृशं प्रयोग? तव्यत् प्रयोगः। जन्तुशाला गन्तव्या। कीदृशी जन्तुशाला? अद्य जन्तुशाला गन्तव्या अस्ति। संस्कृतभाषायाः माधुर्यमस्ति एतत्। एतादृशं प्रयोगः अन्यासु भाषासु प्रायः न दृश्यते। So गन्तव्या इति विशेषणं for जन्तुशाला। आम्, जन्तुशाला गन्तव्या अस्ति। To be gone, to be visited. Today zoo is to be visited, right? But the to be visited is adjective of zoo. अद्य सर्वैः जन्तुशाला गन्तव्या अस्ति। आङ्ग्लभाषायां कथं वदामः? Today zoo is to be visited by all. Is to be visited. So many words. गन्तव्या, that's it. जन्तुशाला गन्तव्या अस्ति। तव्यत् प्रत्ययः। पित्रा अपि अस्माभिः सह आगम्यते। कीदृशः प्रयोगः? So आगम्यते is कर्मणि। गम धातुः सकर्मकः खलु? आ उपसर्गयुक्तः गम धातोः कर्मणि प्रयोगः आगम्यते। तर्हि अत्र कर्ता कः? पित्रा अस्माकं आगम्यते is पिता। पिता कर्ता खलु? पिता। तर्हि एकं कार्यं कुर्मः। गोकुल महोदय, अस्य कर्तरि प्रयोगं कृत्वा वदतु। The last sentence? No, the pita, pita api asmabhihi. Third sentence, second, like mata vadati. पित्रा अपि अस्माभिः सह आगम्यते इत्यस्य कर्तरि Pitra is a tritiya, right? तृतीया, सत्यम्। Will be pita then, right? पिता अपि अस्माभिः सह आगच्छति। कर्तरिप्रयोगे आगच्छति खलु? पिता अपि अस्माभिः सह आगच्छति। अस्माभिः सह तस्य परिवर्तनं न भवति। यथा अहं गतकक्षायामपि दर्शितवान्, केवलं कर्तृपदं क्रियापदं कर्मपदं यदि कर्मणि प्रयोगः अस्ति चेत्, भावे प्रयोगे केवलं कर्तृपदं क्रियापदं, तत्र एव अस्माकं लक्ष्यं। तर्हि पिता अपि अस्माभिः सह आगच्छति। तस्य अत्र भावे कर्मणि प्रयोगः एव वक्तुं शक्नुमः, कुत्र इति दत्तं नास्ति।
गम धातुः तु सकर्मकः पित्रा इति तृतीयान्तं तृतीया एकवचनं पिता इत्यस्य सर्वे जानन्ति वा आम् पित्रा पितृभ्यां पितृभिः तृतीया पितृ इति प्रातिपदिकं पिता पितरो पितरः पितरं पितरो पितरः न पितॄन् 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 True. पितॄन् तत्र ऋकारान्त पितॄन् अनन्तरं पित्रा पितृभ्यां पितृभिः तृतीया स्पष्टं तर्हि पित्रा अपि अस्माभिः न सह आगम्यते अनन्तरं न स्मर्यते किं कीदृशं प्रयोगः स्मर्यते रूपं दृष्ट्वा वक्तुं शक्नुमः खलु अन्ते एकारः आत्मनेपदिवत् रूपं दृश्यते तस्मात् पूर्वं यकारः अस्ति तर्हि प्रायः कर्मणि अथवा भावे प्रयोगः तर्हि अस्य गिरा महोदय प्रयत्नं करोतु कर्तृप्रयोगे कथं वदामः त्वं हम्म स्मरसि सत्यम् उत्तमम् Yeah. न स्मरसि किम् उत्तमं तादृशम् उत्तमं तर्हि विवेकः किं वदति आं स्मृतम् उमेशप्रकाशराधिके so before he gets up what does he do He wants everybody else to get up also. right and then there's a mention about bathroom most likely bathrooms are shared right so you Yes. get up use the bathroom and I'll go the last the usual trick The story of our lives. Yeah. exactly this is actually happening in India so there are some things that are very specific to India like pitra asmabhihi sah agamyate iti there's a special mention here that doesn't happen over here right wherever mata goes pita goes anyways शनिवासरे भवतु वा रविवासरे भवतु तर्हि विवेकः किं वदति उत्थीयतां सर्वैः उत्थीयतां तर्हि अत्र पश्यन्तु सर्वैः उत्थीयतां तत्र सर्वैः किं वचनं बहुवचनं यद्यपि बहुवचनं तथापि भावे प्रयोगरूपं क्रियापदस्य एकवचनान्तम् उत्थीयन्ताम् इति नास्ति किमर्थं स्था धातुः अकर्मकः तस्य केवलं भावे प्रयोगः स्पष्टं वा सर्वैः उत्थीयताम् अस्तु अग्रे स्नानादिकं शीघ्रं समाप्यताम् तर्हि किं समाप्यताम् स्नानादिकम् अत्र कर्म अस्ति कर्मपदं स्नानादिकं किं समाप्यतां स्नानादिकं तस्मात् कारणात् समाप्यताम् इति एकवचनान्तं स्पष्टं शीघ्रम् इति So what does snanadikam mean? Like, I would think that it would say snan, etc. etc. Snan, etc. etc. Right? Adikam. Brush भी कर लो types. So getting ready, brush, or whatever else. Exactly. Finish off everything. Finish off everything. Don't keep on occupying the bathroom. Just go in once, finish everything, come out. Until then, I'm sleeping. Correct. स्नानादिकं यद्यपि अत्र आदि इति एट्सेट्रा अस्ति रूपम् एकवचनम् इति चिन्तयतु स्नानादि अत्र स्नान् एट्सेट्रा इति उक्तमस्ति तत्र बहवः अंशाः सन्ति किन्तु स्नानादि इति एकवचनं स्नानादयः बहुवचनं स्नानादि इति एकवचनं स्नानादयः बहुवचनं अत्र स्नानादिकम् एकवचनमेव So this is karmani prayog. Satyam. Satyam. So what is the dhatu here? It's samapya. So this is right. So there's a different types of prayah ma dhatu.
स उपसर्ग इति किञ्चित् भवेत्. So what happens is many places, whatever is the noun, that noun itself is sometimes used to create dhatus. There is one separate way of creating new dhatus. Okay. So here there is a little bit complex process. Let's just focus on what its meaning is. Samapayati iti vadamah खलु. समापयति कार्यं समापयतु कार्यं समापयति. प्रायः तत्र मा धातुः to measure, so it's modifying there. मापयति समापयति इति कथम् आगतम् इति द्रष्टव्यं, किन्तु समापयति समाप्यताम् इति. तत्र कुत्रचित् किं भवति, पकारः आगच्छति मध्ये, यथा ज्ञा धातुः ज्ञापयति. ज्ञापयति means to give knowledge. ज्ञापयति. तथैव मा धातु मापयति, तत्र माप्यताम्. So if this is karmani, then if it is snanadikaha, if we do that, then samapyatam will also change. It will change. Okay. सत्यं. स्नानादिकानि समाप्यन्ताम् भवितुमर्हति. अस्तु. तर्हि अद्य वयं जन्तुशालां द्रष्टुं गच्छामः इति कर्तरिप्रयोगः. तर्हि तस्य वन्दना महोदया कर्मणि प्रयोगे करोतु. Because this is lat lakar रूपं, should be easy. अद्य वयं जन्तुशालां द्रष्टुं गच्छामः. तर्हि तत्र क्रियापदं किम्? गच्छामः. कर्तृपदं किम्? वयं. वयं. कर्म किम्? जन्तुशालां. जन्तुशालां जन्तुशाला द्रष्टुं गच्छामः. तर्हि अत्र जन्तुशालायाः, I think this might get slightly complicated. जन्तुशालां द्रष्टुं. This is tumun pratyaya, right? Tumun pratyanta. That's what is used here. So this directly, what happens is drashtum. So that will stay same. Tumun pratyanta. Tumun pratyanta avyanta asti. Tasya parivartanam na bhavati. Tumun doesn't change its form because of the tense or vachanam. So jantushalam drashtum. Keep that as is. Even jantushalam will be as it is? Right. Because jantushalam is tied with drashtum. Okay. Right. Jantushalam. Kimartham jantushalam abhavat? Because the moment drashtum came, kim drashtum? Jantushalam. So if we remove drashtum, right? We say adya vayam jantushalam gacchama. Let's keep it that way. Yeah, I like that. So to make it less complicated, let's just think adya vayam jantushalam gacchama. Samichinam vakyam. Na tatra So then vayam will be asmavihi. Ha, karotu parivartan. Ha. Adya asmavihi jantushala. So karmani prayog, right? So gamyate. No, sorry, gamyan. No. Gamyate. Kimartham gamyate? Jantushala ekvachanam. Okay. Gamyate. कर्मानुगुणं परिवर्तनं खलु. जन्तुशाला गम्यते कैः? अस्माभिः. अद्य तु यथा पूर्वं तत्र परिवर्तनं नास्ति. बहु उत्तमम्. अग्रिमं किं भवति? पिता किं वदति? शैलजे, like in India, भवत्या शीघ्रं पाकः निर्मीयताम्. Or here in America, he would have already been in kitchen. So Shailaja is the mata. Yeah, Shailaja is mata. He is saying Shailaje bhavatya shigram pakah nirmiyatam. Avashyakam chet sarvesham sahayam svikriyatam. Oh, he offered. That is graceful. Avashyakam chet parantu. Avashyakam chet kesham sahayam sarvesham annesham. Bharatiya prasanga. Here probably the guy is already in the kitchen washing dishes and cooking. Yes. Maybe everybody is like loading the car, everything. Yep. There. So we should maybe change this story slowly.
आवश्यकं चेत् नववादने प्रस्थानं कुर्मः तावता सर्वैः सज्जैः भूयताम्। तर्हि द्वितीयवाक्यं किं? भवत्या शीघ्रं पाकः निर्मीयताम्। निर्मीयताम्। निर्माति। निर्माति इत्युक्ते लट्लकार भवति। टु क्रियेट् निर्माणं। तत्रापि मा धातुः एव निर्माति। तर्हि किं भवति अत्र लट् कर्तरिप्रयोगे कः करोति प्रयत्नः? कः कर्तुम् इच्छति? First identify someone. Anybody take a stab at it? So bhavatya. So this is lot lakar, but you are saying do kartari? Do kartari. I'm asking who wants to do kartari. I want one of you to first give it a shot, and then we can discuss. Raise your I can hand. try. Go ahead, Vandana ji. So I start from the back. So nirmiyata will become nirmati Nirmati. or nirmati. And bhavatya is tritiya vibhakti. So it will be bhavati. Bhavati. Uttamam. शीघ्रः शीघ्रम का शीघ्र हो जाएगा ना? शीघ्रम शीघ्रम ही रहेगा. शीघ्रम द्वितीय. शीघ्रम. What is pakah? Paka is cooking. Cooking. Okay. Paka is actually not cooking. It's cooked food. Cooked food. Cooked food. Okay. Cooking is pachanam. Pakam. Pachanam. Pachati. So then bhavati शीघ्रम pakah. No, pakam. I think. Pakam nirmati. निर्माति will be lat lakar. किन्तु अत्र किं लोट् लकार भवति. तो निर्मातु. Nirmatu. Nirmatu is, I think, is the right term there. To see ma dhatu. Which dhatu? Ma dhatu. Ma comes in many places. Ma is to measure, it is sakarma. Right. But there is also the nir comes there, right? So nir changes its meaning. Either it's changing the meaning of adadi, jahatyadi, and divadi. It comes in many. I think this is adadi eva. Ma ityasya kim bhavati? Matu. Uttamam. Lotlakara matu. Nirmatu. Nirupasargena tasya parivartanam. Astu. Agrimam vakyam. Spashtam tavatparyantam? I'm deliberately going slow on this one because the topic is also different. There is lot lakar. There is bhavi prayoga kutrachit. Kutrachit karmani prayoga. So there's few concepts coming together. Astu. Agrimam vakyam. Avashyakam chet sarvesham sahayyam svikriyatam. Atra kartrapadam kim? Katru is sarvesham. No. Kam uddishye? Implied. Shailaja. Bhavati eva. Shailaja. Bhavati. Satyam. Bhavati eva. यदि भवति अत्र स्थापयामः चेत् कथं वदामः? भवत्या. यथा पूर्वस्मिन् वाक्ये अस्ति खलु शीघ्रं पाकः निर्मीयताम् तत्र भवत्या आसीत् तदेव पदम् अत्रापि स्थापयितुं शक्नुमः. भवत्या आवश्यकं चेत् सर्वेषां साहाय्यं स्वीकरोतु. So you do it then, Parag Mahoday. कर्तरि प्रयोगे परिवर्तनं करोतु. भवति आवश्यकं चेत् सर्वेषां साहाय्यं स्वीक्रियतु. स्वीकरोतु. करोतु. स्वी इति उपसर्ग. स्वीकरोतु. स्पष्टम्? इति कर्तरि प्रयोगे. अत्र कर्मणि प्रयोगे कः भेदः आङ्ग्लभाषायां वदामः चेत्? कर्तरि प्रयोगस्य आङ्ग्लभाषायां किं भवति? If you Shailaja, if you need, then we all will help. If you need help. Take help from others. Take help from others. Take help from others. Yes. Take help from everyone. If needed, take help from everyone.
That is कर्तरि प्रयोगः. कर्मणि प्रयोगे किं भवति? If needed. If needed by you. Yeah. That is same. If needed, you could be assisted by others. You can be. Tavad bhavitum. There is no closest translation, but I don't like the English translation anyways, but just to make sure that the meaning is understood. Astu. Anyat kimasti navavadane prasthanam kurmah. Prasthanam ityukte? Depart. अत्रापि स्था एव धातुः. तिष्ठति यत्र यः धातुः अस्ति खलु सः एव धातुः अत्रापि. पर उपसर्गः भिन्न अर्थः. प्रस्थानम् इत्युक्ते गमनं तत्र डिपार्चर प्रस्थानं कुर्मः. नववादने यत्र कालस्य विषयः अस्ति तत्र सप्तमी भवति. नववादने वयं जानीमः. नववादने कुर्मः इति कीदृशं रूपं? बहुवचन उत्तमपुरुष. तर्हि अस्य कर्मणि करोतु. कर्तरि प्रयोगे अत्र कर्ता कः? वयं. तर्हि पूर्णं वाक्यं कथं वदामः? कर्तृपदम् उपयुज्य वयं नववादने प्रस्थानं कुर्मः. तत्र क्रियापदं किम्? प्रस्थान. कर्तृपदं किम्? वयं. कर्मपदं किम्? प्रस्थानं. तर्हि गिरा महोदयस्य कर्मणि करोतु. अस्माभिः नववादने प्रस्थानं कुर्वन्ति. प्रस्थानम् इति कर्म. क्रोधातोः कर्मणि प्रयोगे क्रियते. That's it. क्रियते. प्रस्थानं क्रियते. कर्मणि प्रयोगे प्रस्थानं नपुंसकलिंग. Always. Wherever there is this ending with an. चलनं, पठनं, प्रस्थानं, गमनं सर्वत्र एकवचन नपुंसकलिंग रूपम्. That is why there is no transformation there. Okay. प्रस्थानं will remain as is. कुत्रापि क्रियापदस्य भावः यत्र सूचितं भवति तत्र अन् प्रत्यय आगच्छति. तत्र गमनं, चलनं, पठनं एतादृशं वयम् अस्माभिः रूपाणि दृष्टानि खलु. तत्र सर्वत्र एकवचन नपुंसकलिङ्गमेव अस्ति. तत्र भेदः नास्ति. तर्हि प्रस्थानम् इति कर्मपदं. कर्मणि प्रयोगे कर्मानुगुणं कर्मणः वचन लिङ्गानुगुणं क्रियापदस्य न तु लिङ्गानुगुणं वचनानुगुणं परिवर्तनं भवति खलु. प्रस्थानं क्रियते कैः? अस्माभिः. स्पष्टं? यथा गिरा महोदया उक्तवती तत् समीचीनम्. अग्रे किं भवति? तावता इत्युक्ते किम्? until then. So this term just by itself means tavata. It's not a pair of the yavat tavat. Don't confuse that over here. Yavat tavat is bhinnam. Tavata just by itself means until then. Sarvaihi sajjaihi bhuyatam. Sarvaihi sajjaihi bhuyatam. Bhuyatam. लट्लकारे किम्? कर्तरि प्रयोगे किम्? कर्तरि प्रयोगे भवति. नो चेत् अस्ति. भूयते भवति खलु. तर्हि तस्य लोट् लकार रूपं किम्? अस्तु. भवतु समानार्थकम्. अस्तु भवतु. द्वाभ्यामपि प्रयोगः अत्र चिन्तयितुं द्वयोः अपि अत्र प्रयोगं चिन्तयितुं शक्नुमः. सर्वैः भूयतां. सर्वे भवन्तु. स्पष्टं? सर्वे भवन्तु. कथं भवन्तु? सज्जाः भवन्तु. There is a little different form here, but let's not get confused on that one. एतावत् स्पष्टं चेत् अत्र स्थूलाक्षरैः
यानि पदानि लिखितानि तानि सर्वाणि पदानि अत्र कर्मणि भावे प्रयोगे दृश्यन्ते लोट्लकारे। कः अत्र मुख्यविषयः? लोट्लकारस्य विषयः। लोट्लकारे कथं रूपाणि भवन्ति इति। तदनन्तरं किं? सर्वे मिलित्वा जन्तुशालाम् आगच्छन्ति। Part, what do you call the next episode that starts here. So किञ्चित् प्रश्नः अस्ति वा एतावत् पर्यन्तं? तर्हि अत्र कर्मणि प्रयोगे भावे प्रयोगे च एतादृशानि रूपाणि भवन्ति। तर्हि कीदृशानि रूपाणि इत्युक्ते किं कर्तव्यम् अस्माभिः? एकवारं कस्यचित् आत्मनेपदी धातुनः रूपाणि द्रक्ष्यामः। एकनिमिषम् अत्र शेर् करोमि। मम स्क्रीन् अत्र भिन्ने कुत्र गतः? Lost my browser. It's neither here nor there. What happened? Animation. Monitor selecting up. इदानीं दृश्यते वा? तर्हि अत्र वर्तते धातोः द्रक्ष्यामः, नो चेत् लभधातु। लभधातुः आत्मनेपदी धातुः खलु? तर्हि लभते लभेते तादृशानि रूपाणि भवन्ति कर्तरि प्रयोगे। तस्य लोट् लकार रूपाणि कथं भवन्ति? लभताम्। लोट् लकारे लभतु इति न भवति। यदा पठ धातुः अस्ति चेत् किं भवति? पठतु। पठतां न भवति, पठतु। सत्यम्। अत्र लभ इति आत्मनेपदी धातुः खलु? तस्य लोट् लकारे किं भवति? लभताम्। एकवारं दर्शयामि। पठ धातुः अस्ति चेत् किं तत्र? बट उभयपदः। तो उसके अच्छा तो टेक समथिंग दैट इज ओनली चल ले लीजिए। चल धातु परस्मैपदी एव अस्ति चेत् किं भवति? तत्र लोट् लकारे चलतु। इज अल्टरनेटिव, लेट्स इग्नोर दैट फॉर अ मोमेंट। चलतु। किन्तु आत्मनेपदी धातुना किं भवति? लभताम्। लभतु इति न भवति। स्पष्टम्? कर्मणि भावे प्रयोगे किं भवति? रूपाणि अस्माभिः आत्मनेपद धातु आत्मनेपद रूपाणि यथा भवन्ति तथैव भवति खलु? दिस इज ऑलवेज क्लियर। कर्मणि भावे वी नेवर हैव पठ्यति इति न भवति, पठ्यते। क्लियर? धातुः आत्मनेपदी भवतु परस्मैपदी भवतु, कर्मणि भावे प्रयोगे धातोः रूपाणि यथा आत्मनेपदी धातुनः रूपाणि सन्ति तथैव भवन्ति। इज दैट पार्ट क्लियर? जस्ट अ रिमाइंडर। Yes. So for bhave prayoga, if it is atmanepadi dhatu, it's the same loat lakara. Karmani bhave prayoge, right? So the forms that are there, they look like atmanepadi dhatu's forms, like this: labhate, labhete, labhante. उदाहरणार्थं यद्यपि चल धातुः परस्मैपदी, तस्य रूपाणि कथं भवति? चल्यते, चल्येते, चल्यन्ते, तावदेव। क्लियर? पठ्यते, पठ्येते, पठ्यन्ते, that is clear. So lot lakar रूपाणि अपि तथैव. So you will never see lot lakar forms in bhave or karmani prayoge that are ending with like pathatu, labhyatu, ito nasti. Is that clear? Yeah. Okay. तर्हि अत्र किं भवति? लभतां, लभेतां, लभन्ताम्। एतेषाम् एकवारं स्पष्ट ध्यानेन पश्यन्तु। लभतां, लभेतां, लभन्तां, लभस्व, लभेथां, लभध्वं, लभै, लभावहै, लभामहै। लोट् लकार रूपाणि। यथा करवावहै इति वदामः खलु? मा विद्विषावहै, लोट् लकार रूपम्।
सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै वयं करवावहै मा वयं विद्विषावहै लोट लकारोपम. We are giving instructions to ourselves there. तर्हि एतानि लोट लकार रूपाणि. तर्हि अत्र कथायां पश्यन्तु सर्वत्र उत्थीयतां स्वीक्रियतां यद्यपि कृ धातुः परस्मैपदी तत्र स्वीक्रियन्तु इति नास्ति. स्वीक्रियतां स्वीक्रियतु इति नास्ति. स्वीक्रियतां यथा परस्मै आत्मनेपदी धातूनां रूपाणि. अस्तु. तर्हि अयम् एकः विषयः. तत् स्पष्टं चेत् केवलं quickly we can look at some of the forms. अत्र पश्यन्तु फलके लिखिताः सूचनाः पठ्यन्ताम्. फलके इत्युक्ते बोर्ड, नोटिस बोर्ड और व्हाटएवर. श्वेतफलकं कृष्णफलकं किमपि वक्तुं शक्नुमः. व्हाइट बोर्ड ब्लैक बोर्ड इति. फलके लिखिताः सूचनाः पठ्यन्ताम्. So the moment there is पठ्यन्ताम्, कः पुरुषः अत्र? प्रथम पुरुष बहुवचन. प्रथम पुरुष बहुवचन रूपम् इति वयं जानीमः खलु. अत्र दृष्ट्वा लभतां लभेतां लभन्तां लभन्तां प्रथम पुरुष बहुवचन रूपम्. तर्हि अत्र प्रायः कर्ता कः? So she is asking everybody to read. So it is tvam, yuvam, yuyam. Yuyam iti chintayanto. The main thing over here is कर्मणि प्रयोगे कर्मणः पुरुषवचनानुगुणं क्रियापदस्य परिवर्तनम् इति वयं जानीमः. अत्र सूचनाः पठ्यन्ताम्. सूचनाः इत्युक्ते नोटिस् मेसेजेस् पठ्यन्ताम्. तर्हि सूचनाः इति तस्य कः पुरुषः? प्रथमपुरुषः. लतावत् प्रथमपुरुष बहुवचनम् इति. यूयमपि नास्ति वयमपि नास्ति. So कर्मणि भावे प्रयोगे the uttama madhyama purusha could get a little bit confusing. Most of the times you will see only prathama purusha, because what happens is rarely is the uttama madhyama purusha as a karma. Very rarely. Are you following? So maybe I'll get some complex examples next class, but generally you will see only prathama purusha. तर्हि सूचनाः इत्येव वदामि चेत् तस्य पुरुषः कः? प्रथमपुरुषः. जगति विद्यमानाः सर्वाणि वस्तूनि प्रथमपुरुषे एव. But why is there a Purusha associated to Suchana? I mean, no. If I ask you this simple question, Suchanaha iti padamasti. So if that is used in a sentence, then Kriyapadam will take what form? Purusha, what will be the Purusha? Bahuvachanam is one thing. Bahuvachan Kriyapadam, yes. The Purusha will be what? Where will you say Uttama Purusha? It depends on who doing it, right? It's correct. Yeah. When will I say Uttama Purusha? Either it is Aham, Avam, Vayam. Period. Vayam. Yeah. Right. If it is Tvam, Yuvam, Yuyam, Uttama Purusha. Clear? Madhyama Purusha. Madhyama Purusha. Kshamata. Madhyama Purusha. Everything else is Prathama Purusha. Right? So over here, Suchanaha. Our focus is on Suchanaha. Karmani prayoge, or focus is on the karma. Suchanaha. Karma is not aham. Karma is not tvam. Asmad yushmat padam nasti. Therefore, this will be always in. Okay, I got it. So if it is not specified, you assume. Prathama. I think I'll give you one example. How are we doing on time? Okay, another 12 minutes we can go. Let's see how this goes. There's always a little risk of adding to the confusion, but let's give it a shot. This is an important topic. So let's say aham tvam pashyami. How about that?
Okay. Before that, let's take a simple one. Aham grantham pashyami. क्षम्यताम्. कर्तरी प्रयोगः खलु, तस्य कर्मणि प्रयोगे परिवर्तनं करोतु. मया वेरी गुड. ग्रन्थः पश्यते क धातु न पश्यामि इति पश्यति दृश् धातु. ओह दृश्यते दृश्यते स्पष्टं. दृश् धातु वयं जानीमः तत्. मया ग्रन्थः दृश्यते. उत्तमम्. अत्र अहं त्वं पश्यामि. अत्र किं भवति? कर्म किम् अत्र? What do we start with? We first start with कर्मणि प्रयोगे. त्वं remains as it is. अहं त्वां, क्षम्यताम्, अत्र त्वां नास्ति, मिस्टेक्. त्वां, it should be त्वां, द्वितीया खलु. अहं त्वां पश्यामि. So त्वां तस्य प्रथमा विभक्तिरूपं त्वं किं भवति अत्र? अहं will become मया. That's also simple. अत्र किं भवति? दृश्यते. किं दृश्यसे दृश्यामः. No, sorry, दृश्य. One option was दृश्यते. Then what is the difference? ग्रन्थः दृश्यते. कः पुरुषः? प्रथमपुरुषः. त्वं दृश्यते. कः पुरुषः? मध्यम. किं भवति अत्र? दृश्यसे. Get it? Now let's say this one. Tvam mam pashyasi iti vakyamasti. Tvam mam pashyasi. Arthah spashtah? You are seeing, you see me. You see me. In very simple, loose English translation. तर्हि माम् इत्यस्य किं भवति कर्मणि प्रयोगे? अहं. Come on. त्वया अहं किम्? It will be uttama purush. दृश्यस्. किम्? So, if you look at any of our labhate, labhase, labhe, drashte, drishyase, drashye. Because of aham, no? Because of aham it becomes Correct. Okay. So these kinds of forms you rarely see, was my point. Because in kartri prayoga, either it is asmad, yushmad or somebody else. Karma is normally just in prathama purusha. Rarely you see in this form, karma. That's all. Clear? Yes. Riyatra kim bhavati. But form is possible. This type of usage is very much possible. Tvaya aham drashye. No problem. Completely valid. Atra kim bhavati? Suchanaha pathyantam. So pathyantam is associated with what? Its purush is associated with karmanaha purushah kaha. Karmanaha vachanam kim? Karma kim asti atra? Suchanaha. कर्तरि प्रयोगे कथं वदामः इति? भवन्तः सर्वे फलके लिखितान् सूचनान् पठन्तु. भवन्तः सर्वे फलके लिखितान् सूचनान्. सूचना इति स्त्रीलिङ्गपदमस्ति, तस्मात् सूचनाः न तु सूचना. लता लते लताः, लतां लते लताः एव खलु. स्त्रीलिङ्गपदस्य द्विवचन बहुवचनान्तं रूपं सेम्. तर्हि भवन्तः सर्वे फलके लिखिताः सूचनाः पठन्तु. किन्तु अत्र लिखिताः सूचनाः पठ्यन्ताम् इति भवति. यद्यपि अहं यूयं वदामि, किमपि वदामि, तर्हि परिवर्तनं न भवति. अस्तु, स्पष्टम् एतत्? तर्हि किं कुर्मः? यदा भवन्तः एतस्य पठनं करोति, क्षम्यताम्,
प्रायः तस्य कर्तरि अपि परिवर्तनं करोतु एकवारं. while you are reading this also mentally see what is happening there. अभ्यासाः तु सन्ति एव. अभ्यासान् तु अवश्यमेव कुर्वन्तु. अत्र अभ्यासान् अपि सन्ति बहवः यथा अत्र सन्ति. यथा अत्र अग्रिमे पुटे एव अस्ति. कर्तरि प्रयोगः अस्ति. भवति कर्तव्यं स्मरतु. कर्मणि प्रयोगः कथं भवति? कर्तव्यं स्मरतु. कर्तव्यम् इति अत्र कर्मपदम्. अत्र कर्तव्यमेव भवति. तत्र नपुंसकलिङ्गपदं. स्मरतु इत्यस्य स्थाने स्मर्यताम्. यदि अत्र भवति कर्तव्यं स्मरति इत्येव अस्ति चेत् किं भवति? लट्लकारे एतद् लोट् लकारः खलु. कर्तरि लोट् कर्मणि लोट्. स्मर्यते. हा, अत्र भवति कर्तव्यं स्मरतु इति लोट् लकार कर्तरि. स्मर्यताम् इति लोट् लकार कर्मणि. यदि अत्र अहं केवलं लट् लकार सुलभ उदाहरणं चिन्तयामि चेत् भवति कर्तव्यं स्मरति स्टेट्मेंट्. तस्य कर्मणि किं भवति? भवत्या कर्तव्यं स्मर्यते. तावदेव. शिशुः दुग्धं पिबति. अत्र किं भवति? शिशुना दुग्धं पीयते. उत्तमं. पीयते. किन्तु अत्र पिबतु अस्ति. पिबति इत्यस्य स्थाने. तर्हि अत्र पीयताम् इति भवति. तावदेव अन्यानि उदाहरणानि दर्शनानि. लेखकः गद्यानि लिखतु. लेखकः गद्यानि लिखति इति चिन्तयतु. सुलभम् उदाहरणं लट्लकारस्य. लेखकः गद्यानि. गद्यानि मीन्स् प्रोज. लेखकेन गद्यानि लिख्यते. लेखकेन गद्यानि लिख्यन्ते. लिख्यन्ते. किमर्थं? गद्यानि. किन्तु लोट् लकारे लेखकः गद्यानि लिखतु. कर्तरि कर्मणि लेखकेन गद्यानि लिख्यन्ताम्. स्पष्टं? So karmani bhave also you have all the lakaras now. Initially we started with lat lakara. Then we said no, hang on a second. For everything there is kartri prayogana kevalam lat lakara. There is lotasti. We got 10 lakaras. Out of them we focus on 4 or 5. Now once we introduce to karmani or bhave, the whole 10 tables are also applicable to karmani and bhave. Okay. So I think, but once we get the concept, we can expand on it. Spashtam va etatparyantam sarvam? So it avashishtam kimapi yatatra asti tasya patanam karotu. Yatha patati tasmin avasare eva shanaihi patitva यदि वाक्यं साक्षात् कर्तरि अस्ति चेत् कर्मणि प्रयोगः कथं भवितुमर्हति, कुत्रचित् कर्मणि न भवति, भावे भवति इत्यस्य चिन्तनं भवतु. क्रियापदं किं तस्य अन्वेषणं कृत्वा अयं धातुः सकर्मकः कर्मकः वा तस्य रूपं कर्मणि भावे भवति वा न वा इत्यस्य चिन्तनं भवतु. तद् एकवारं समीचीनतया भवति चेत् अभ्यासान् गृहपाठरूपेण सुलभतया कर्तुं शक्नुवन्तु. Then everything will be solidified. By the time we finish the chapter, concepts will be clear. Astu. स्थगयामः तर्हि अत्र प्रश्नाः न सन्ति चेत् स्थगयितुं शक्नुमः. अस्तु. तर्हि अन्तिमां प्रार्थनां गिरा महोदय कुर्यताम्. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ. श्री गुरुभ्यो नमः. हरिः ॐ. हरि ओम. नमस्ते. पुनर्मिलामः. धन्यवादः. धन्यवादः.